श्रीगणपतिनामाष्टकम्। विष्णु उवाच गणेशं एकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थ च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च णश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मात् देकदन्तं नमाम्यहम्। दिनार्थवाचको हेश्च रम्भः पालकवाचकः परिपालकं दिनानां हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारो च यत्कर्णौ विघ्नवारणकारणौ सम्पद्दौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तद्गजेन्द्रवक्त्रयुतं गजवक्त्रं नमाम्यहम्। गुह्शास्त्रे च जातो य माविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य वेदे च तदा कूपं तथा कुरु। एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनतेयादयतो रगाः गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवं पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद्ध्रुवम्। श्रीगणपतिनामाष्टकम्। विष्णु उवाच गणेशं एकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थ च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च णश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मात् देकदन्तं नमाम्यहम्। दिनार्थवाचको हेश्च रम्भः पालकवाचकः परिपालकं दिनानां हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारो च यत्कर्णौ विघ्नवारणकारणौ सम्पद्दौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्ध्नि मुनिदत्तकं तद्गजेन्द्रवक्त्रयुतं गजवक्त्रं नमाम्यहम्। गुह्शास्त्रे च जातो य माविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य वेदे च तदा कूपं तथा कुरु। एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनतेयादयतो रगाः गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवं पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं
महाजड़ः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम्। श्रीगणपतिनामाष्टकम्। विष्णु उवाच गणेशं एकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थ च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च णश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मात् देकदन्तं नमाम्यहम्। दिनार्थवाचको हेश्च रम्भः पालकवाचकः परिपालकं दिनानां हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारो च यत्कर्णौ विघ्नवारणकारणौ सम्पद्दौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्ध्निं मुनिदत्तकं तद्गजेन्द्रवक्त्रयुतं गजवक्त्रं नमाम्यहम्। गुह्शास्त्रे च जातो य माविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य वेदे च तदा कूपं तथा कुरु। एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतेयादयतो रगाः। गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवं पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजड़ः कवीन्द्रश्च विद्यावांश्च भवेत् ध्रुवम्। श्रीगणपतिनामाष्टकम्। विष्णु उवाच गणेशं एकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं नामाष्टार्थ च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानार्थवाचको गश्च णश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मात् देकदन्तं नमाम्यहम्। दिनार्थवाचको हेश्च रम्भः पालकवाचकः परिपालकं दिनानां हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारो च यत्कर्णौ विघ्नवारणकारणौ सम्पद्दौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्ध्निं मुनिदत्तकं तद्गजेन्द्रवक्त्रयुतं गजवक्त्रं नमाम्यहम्। गुह्शास्त्रे च जातो य माविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य वेदे च तदा कूपं तथा कुरु। एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतेयादयतो रगाः।
गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवं। पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं। महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम्। श्रीगणपतिनामाष्टकम्। विष्णु उवाच गणेशं एकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं। नामाष्टार्थ च पुत्रस्य शृणु मातर्हरप्रिये। स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं। ज्ञानार्थवाचको गश्च णश्च निर्वाणवाचकः। तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः। बलं प्रधानं सर्वस्मात् देकदन्तं नमाम्यहम्। दिनार्थवाचको हेश्च रम्भः पालकवाचकः। परिपालकं दिनानां हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः। विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा। पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं। शूर्पाकारो च यत्कर्णौ विघ्नवारणकारणौ। सम्पद्दौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्ध्निं मुनिदत्तकं। तद्गजेन्द्रवक्त्रयुतं गजवक्त्रं नमाम्यहम्। गुह्शास्त्रे च जातो य माविर्भूतो हरालये। वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं। पुत्रस्य पश्य वेदे च तदा कूपं तथा कुरु। एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं। त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनतेयादयतो रगाः। गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवं। पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं। महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम्। श्रीगणपतिनामाष्टकम्। विष्णु उवाच गणेशं एकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं। नामाष्टार्थ च पुत्रस्य शृणु मातर्हरप्रिये। स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं। ज्ञानार्थवाचको गश्च णश्च निर्वाणवाचकः। तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः। बलं प्रधानं सर्वस्मात् देकदन्तं नमाम्यहम्। दिनार्थवाचको हेश्च रम्भः पालकवाचकः। परिपालकं दिनानां हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः। विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा। पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं। शूर्पाकारो च यत्कर्णौ विघ्नवारणकारणौ। सम्पद्दौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्ध्निं मुनिदत्तकं। तद्गजेन्द्रवक्त्रयुतं गजवक्त्रं नमाम्यहम्। गुह्शास्त्रे च जातो य माविर्भूतो हरालये। वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं। पुत्रस्य पश्य वेदे च तदा कूपं तथा कुरु। एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं। त्रिसन्ध्यं यः पठेन्नित्यं
स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनते यादयतो रगाः। गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवं पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं। महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम्। श्रीगणपतिनामाष्टकम्। विष्णु उवाच गणेशं एकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं। नामाष्टार्थ च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं। ज्ञानार्थवाचको गश्च णश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मात् देकदन्तं नमाम्यहम्। दिनार्थवाचको हेश्च रम्भः पालकवाचकः परिपालकं दिनानां हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं। शूर्पाकारो च यत्कर्णौ विघ्नवारणकारणौ सम्पद्दौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्ध्निं मुनिदत्तकं तद्गजेन्द्रवक्त्रयुतं गजवक्त्रं नमाम्यहम्। गुह्शास्त्रे च जातो य माविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य वेदे च तदा कूपं तथा कुरु। एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनते यादयतो रगाः। गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवं पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं। महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम्। श्रीगणपतिनामाष्टकम्। विष्णु उवाच गणेशं एकदन्तं च हेरम्बं विघ्ननायकं लम्बोदरं शूर्पकर्णं गजवक्त्रं गुहाग्रजं। नामाष्टार्थ च पुत्रस्य शृणु मातर्हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं। ज्ञानार्थवाचको गश्च णश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मात् देकदन्तं नमाम्यहम्। दिनार्थवाचको हेश्च रम्भः पालकवाचकः परिपालकं दिनानां हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदत्तैश्च नैवेद्यैर्यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं। शूर्पाकारो च यत्कर्णौ विघ्नवारणकारणौ सम्पद्दौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्ध्निं मुनिदत्तकं तद्गजेन्द्रवक्त्रयुतं गजवक्त्रं नमाम्यहम्। गुह्शास्त्रे च जातो य माविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतन्नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य वेदे च तदा कूपं तथा कुरु।
एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतेयादयतो रगाः। गणेश्वरप्रसादेन महाज्ञानी भवेद् ध्रुवं पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम्।